ओम श्री गणेश दिव्य दुर्ग स्तोत्रम। प्रिय भक्तों, श्री गणेश दिव्य दुर्ग स्तोत्र भगवान श्री गणेश जी और माँ दुर्गा की कृपा प्राप्त करने के लिए पढ़ा जाने वाला एक अत्यंत ही शक्तिशाली स्तोत्र है। इस स्तोत्र को श्रवण करने से सभी प्रकार की मनोकामनाएं पूर्ण होती हैं। भगवान श्री गजानन महाराज रिद्धि सिद्धि सुख एवं समृद्धि को प्रदान करने वाले हैं और वहीं पर माँ भगवती आदि शक्ति दुर्गा जी सभी प्रकार के मनोरथों को तो सिद्ध करती ही हैं। आदि शक्ति हैं, करुणामयी हैं और कृपामयी हैं, जो अपने भक्तों के ऊपर सदैव अपनी कृपा दृष्टि बरसाती हैं और अपने भक्तों की हर मुराद को पूर्ण करती हैं। इस स्तोत्र को जो भी भक्त नित्य श्रद्धा और भक्ति के साथ में श्रवण करते हैं, उसे जीवन के हर क्षेत्र में सफलता प्राप्त होती है और सृष्टि के हर असंभव कार्य आसानी से संभव कराने वाला यह पावन स्तोत्र है। तो आइए श्रद्धा और समर्पण भाव से इस पावन स्तोत्र को श्रवण करते हैं। श्री गणेश दिव्य दुर्ग स्तोत्रम। श्री कृष्ण उवाच वदस्यो महानाथ पार्वती रमणेश्वरा दैत्य संग्राम वेलायां स्मरणीयं किमीश्वर। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्याद् गुह्यतरं महत् गणेश दुर्ग दिव्यं च शृणु वक्ष्यामि भक्तितः। त्रिपुरो वधवेलायां स्मरणीयं किमीश्वर। दिव्य दुर्ग प्रसादेन त्रिपुराणां वधः कृतः। हैरं वस्य दुर्गमिदं वरत्वं भक्तवत्सला। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गे वैनायकं शुभं। संग्रामे च श्मशाने च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्राच्यां रक्षतु हैरम्बः आग्नेयाम् अग्नितेजसा। यां यां लम्बोदरो रक्षेत् नैत्यां पार्वती सुतः। प्रतीच्यां वक्रतुण्डश्च वायव्यां वरदा प्रभुः। गणेशः पातु औदिच्याम् ईशान्यां ईश्वरस्तथा। ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः। एवं दश दिशो रक्षेत् हैरम्बो विघ्ननाशनः। हैरम्बस्य दुर्गमिदं त्रिकालं या पठेन्नरः कोटिजन्म कृतं पापम् एकावर्तेन नश्यति। गणेशाङ्गरशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवसमानयेत्। मात्रागमसहस्राणि सुरापानि शतानि च तत्क्षणात् तानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्रतुण्डस्य नरो भुङ्क्ते तु भक्तितः। राज्यदानसहस्राणि तेषां फलमवाप्नुयात्। कदाचित् पथ्यते भक्त्या हैरम्बस्य प्रसादतः। शाकिनी डाकिनी भूत प्रेतवेतालराक्षसाः ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति च दूरतः। भूर्जे वा ताडपत्रे वा दुर्गैरम्बमालिखेत्। करमूले धृतं येन करस्थाः सर्वसिद्धयः। एकमावर्तनं भक्त्या पठे नित्यं तु यो नरः। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथिवीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्।
श्रीगणेशाम्बिकार्पणमस्तु। श्रीकृष्ण उवाच वदस्यो महानाथ पार्वतीरमणेश्वरा दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वरा। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्याद् गुह्यतरं महत् गणेश दुर्ग दिव्यं च शृणु वक्ष्यामि भक्तितः। त्रिपुरवधवेलायां स्मरणीयं किमीश्वर दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः। हैरवस्य दुर्गमिदं वरत्वं भक्तवत्सला। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गे वैनायकं शुभं संग्रामे च श्मशाने च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्राच्यां रक्षतु हैरम्बः आग्नेयाम् अग्नितेजसा यां यां लम्बोदरो रक्षेत् नैत्यां पार्वतीसुतः। प्रतीच्यां वक्रतुण्डश्च वायव्यां वरदा प्रभुः गणेशः पातु औदिच्याम् ईशान्यां ईश्वरस्तथा ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः। एवं दश दिशो रक्षेत् हैरम्बो विघ्ननाशनः। हैरम्बस्य दुर्गमिदं त्रिकालं या पठेन्नरः कोटिजन्म कृतं पापम् एकार्तेन नश्यति। गणेशाङ्गरशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवसमानयेत्। मात्रागमसहस्राणि सुरापानि शतानि च तत्क्षणात् तानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्रतुण्डस्य नरो भुङ्क्ते तु भक्तितः। राज्यदानसहस्राणि तेषां फलमवाप्नुयात्। कदाचित् पच्यते भक्त्या हैरम्बस्य प्रसादतः। शाकिनी डाकिनी भूत प्रेतवेतालराक्षसाः ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति च दूरतः। भूर्जे वा ताडपत्रे वा दुर्गैरम्बमालिखेत्। करमूले धृतं येन करस्थाः सर्वसिद्धयः। एकमावर्तनं भक्त्या पठे नित्यं तु यो नरः। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथिवीदानशतानि च गजदानसहस्रं च गणेशस्तवनात्फलम्। श्रीगणेशाम्बिकार्पणमस्तु। श्रीकृष्ण उवाच वदस्यो महानाथ पार्वतीरमणेश्वरा दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वरा। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्याद् गुह्यतरं महत् गणेश दुर्ग दिव्यं च शृणु वक्ष्यामि भक्तितः। त्रिपुरवधवेलायां स्मरणीयं किमीश्वर दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः। हैरवस्य दुर्गमिदं वरत्वं भक्तवत्सला। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गे वैनायकं शुभं संग्रामे च श्मशाने च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्राच्यां रक्षतु हैरम्बः आग्नेयाम् अग्नितेजसा यां यां लम्बोदरो रक्षेत् नैत्यां पार्वतीसुतः।
प्रतीच्यां वक्रतुण्डश्च वायव्यां वरदा प्रभुः गणेशः पातु औदीच्याम् ईशान्यां ईश्वरस्तथा ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः एवं दशदिशो रक्षेत् हैरम्बो विघ्ननाशनः हैरम्बस्य दुर्गमिदं त्रिकालं या पठेन्नरः कोटिजन्म कृतं पापम् एकावर्तेन नश्यति गणेशाङ्गरशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवसमानयेत् मात्रागमसहस्राणि सुरापानि शतानि च तत्क्षणात् तानि नश्यन्ति गणेशतीर्थवन्दनात् नैवेद्यं वक्रतुण्डस्य नरो भुङ्क्ते तु भक्तितः राज्यदानसहस्राणि तेषां फलमवाप्नुयात् कदाचित् पठ्यते भक्त्या हैरण्यवस्य प्रसादतः शाकिनी दाकिनी भूत प्रेतवेतालराक्षसाः ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति च दूरतः भूर्जे वा ताडपत्रे वा दुर्गे रम्यमालिखेत् करमूले धृतं येन करस्थाः सर्वसिद्धयः एकमावर्तनं भक्त्या पठे नित्यं तु यो नरः कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथिवीदानशतानि च गजदानसहस्रं च गणेशस्तवनात्फलम् श्रीगणेशाम्बिकार्पणमस्तु। श्रीकृष्ण उवाच वदस्यो महानाथ पार्वतीरमणेश्वरा दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वरा। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्याद् गुह्यतरं महत् गणेशदुर्गदिव्यं च शृणु वक्ष्यामि भक्तितः त्रिपुरवधवेलायां स्मरणीयं किमीश्वर दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः हैरण्यवस्य दुर्गमिदं वदत्वं भक्तवत्सला। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गे वैनायकं शुभं संग्रामे च श्मशाने च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात् प्राच्यां रक्षतु हैरम्बः आग्नेयाम् अग्नितेजसा यां यां लम्बोदरो रक्षेत् नैत्यां पार्वतीसुतः प्रतीच्यां वक्रतुण्डश्च वायव्यां वरदा प्रभुः गणेशः पातु औदीच्याम् ईशान्यां ईश्वरस्तथा ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः एवं दशदिशो रक्षेत् हैरम्बो विघ्ननाशनः हैरम्बस्य दुर्गमिदं त्रिकालं या पठेन्नरः कोटिजन्म कृतं पापम् एकावर्तेन नश्यति गणेशाङ्गरशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवसमानयेत् मात्रागमसहस्राणि सुरापानि शतानि च तत्क्षणात् तानि नश्यन्ति गणेशतीर्थवन्दनात् नैवेद्यं वक्रतुण्डस्य नरो भुङ्क्ते तु भक्तितः राज्यदानसहस्राणि तेषां फलमवाप्नुयात् कदाचित् पठ्यते भक्त्या हैरण्यवस्य प्रसादतः शाकिनी दाकिनी भूत प्रेतवेतालराक्षसाः
ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति च दूरतः भूर्जे वा ताडपत्रे वा दुर्गे रम्यमालिखेत् करमूले धृतं येन करस्थाः सर्वसिद्धयः एकमावर्तनं भक्त्या पठे नित्यं तु यो नरः कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथिवीदानशतानि च गजदानसहस्रं च गणेशस्तवनात्फलम् श्रीगणेशाम्बिकार्पणमस्तु। श्रीकृष्ण उवाच वदस्यो महानाथ पार्वतीरमणेश्वरा दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वरा। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्याद् गुह्यतरं महत् गणेश दुर्गदिव्यं च शृणु वक्ष्यामि भक्तितः त्रिपुरवधवेलायां स्मरणीयं किमीश्वर दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः हैरंवस्य दुर्गमिदं वरत्वं भक्तवत्सला। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गे वैनायकं शुभं संग्रामे च संसाने च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात् प्राच्यां रक्षतु हैरम्बः आग्नेयाम् अग्नितेजसा यां यां लम्बोदरो रक्षेत् नैत्यां पार्वतीसुतः प्रतीच्यां वक्रतुण्डश्च वायव्यां वरदा प्रभुः गणेशः पातु औदिच्याम् ईशान्यां ईश्वरस्तथा ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः एवं दशदिशो रक्षेत् हैरम्बो विघ्ननाशनः। हैरम्बस्य दुर्गमिदं त्रिकालं य पठेन्नरः कोटिजन्म कृतं पापम् एकार्तेन नश्यति। गणेशाङ्गरशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवसमानयेत् मात्रागमसहस्राणि सुरापानि शतानि च तत्क्षणात् तानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्रतुण्डस्य नरो भुङ्क्ते तु भक्तितः राज्यदानसहस्राणि तेषां फलमवाप्नुयात् कदाचित् पच्यते भक्त्या हैरम्बस्य प्रसादतः शाकिनी डाकिनी भूत प्रेतवेतालराक्षसाः ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति च दूरतः भूर्जे वा ताडपत्रे वा दुर्गे रम्यमालिखेत् करमूले धृतं येन करस्थाः सर्वसिद्धयः एकमावर्तनं भक्त्या पठे नित्यं तु यो नरः कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथिवीदानशतानि च गजदानसहस्रं च गणेशस्तवनात्फलम् श्रीगणेशाम्बिकार्पणमस्तु। श्रीकृष्ण उवाच वदस्यो महानाथ पार्वतीरमणेश्वरा दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वरा। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्याद् गुह्यतरं महत् गणेश दुर्गदिव्यं च शृणु वक्ष्यामि भक्तितः त्रिपुरवधवेलायां स्मरणीयं किमीश्वर दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः
हैरं वस्य दुर्गमिदं बडत्वं भक्तवत्सला। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गे वैनायकं शुभं। संग्रामे च संसाने च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्राच्यां रक्षतु हैरम्बः आग्नेयाम् अग्नितेजसा। यां यां लम्बोदरो रक्षेत् नैत्यां पार्वतीसुतः। प्रतीच्यां वक्रतुण्डश्च वायव्यां वरदा प्रभुः। गणेशः पातु औदिच्याम् ईशान्यां ईश्वरस्तथा। ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः। एवं दशदिशो रक्षेत् हैरम्बो विघ्ननाशनः। हैरम्बस्य दुर्गमिदं त्रिकालं या पठेन्नरः। कोटिजन्म कृतं पापम् एकार्तेन नश्यति। गणेशाङ्गरशेषेण दिव्यदुर्गेण मन्त्रितं। ललाटं चर्चितं येन त्रैलोक्यवसमानयेत्। मात्रागमसहस्राणि सुरापानि शतानि च तत्क्षणात् तानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्त्रतुण्डस्य नरो भुङ्क्ते तु भक्तितः। राज्यदानसहस्राणि तेषां फलमवाप्नुयात्। कदाचित् पथ्यते भक्त्या हैरम्बस्य प्रसादतः। शाकिनी डाकिनी भूत प्रेतवेतालराक्षसाः ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति च दूरतः। भूर्जे वा ताडपत्रे वा दुर्गैरम्बमालिखेत्। करमूले धृतं येन करस्थाः सर्वसिद्धयः। एकमावर्तनं भक्त्या पठे नित्यं तु यो नरः। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथिवीदानशतानि च गजदानसहस्रं च गणेशस्तवनात्फलम्। श्रीगणेशाम्बिकार्पणमस्तु। श्रीकृष्ण उवाच वदस्यो महानाथ पार्वतीरमणेश्वरा। दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वर। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्याद् गुह्यतरं महत्। गणेश दुर्गदिव्यं च शृणु वक्ष्यामि भक्तितः। त्रिपुरो वधवेलायां स्मरणीयं किमीश्वर। दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः। हैरम्बस्य दुर्गमिदं बडत्वं भक्तवत्सला। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गे वैनायकं शुभं। संग्रामे च संसाने च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्राच्यां रक्षतु हैरम्बः आग्नेयाम् अग्नितेजसा। यां यां लम्बोदरो रक्षेत् नैत्यां पार्वतीसुतः। प्रतीच्यां वक्रतुण्डश्च वायव्यां वरदा प्रभुः। गणेशः पातु औदिच्याम् ईशान्याम् ईश्वरस्तथा। ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः। एवं दशदिशो रक्षेत् हैरम्बो विघ्ननाशनः। हैरम्बस्य दुर्गमिदं त्रिकालं या पठेन्नरः। कोटिजन्म कृतं पापम् एकार्तेन नश्यति। गणेशाङ्गरशेषेण दिव्यदुर्गेण मन्त्रितं। ललाटं चर्चितं येन
त्रैलोक्यवसमानयेत् मात्रागमसहस्राणि सुरापानि शतानि च तत्क्षणात् तानि नश्यन्ति गणेशतीर्थवन्दनात् नैवेद्यं वक्ततुण्डस्य नरो भुङ्क्ते तु भक्तितः राज्यदानसहस्राणि तेषां फलमवाप्नुयात् कदाचित् पथ्यते भक्त्या हैरण्यवस्य प्रसादतः शाकिनी डाकिनी भूत प्रेतवेतालराक्षसाः ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति च दूरतः भूर्जे वा ताडपत्रे वा दुर्गे रम्यमालिखेत् करमूले धृतं येन करस्थाः सर्वसिद्धयः एकमावर्तनं भक्त्या पठे नित्यं तु यो नरः कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथिवीदानशतानि च गजदानसहस्रं च गणेशस्तवनात्फलम् श्रीगणेशाम्बिकार्पणमस्तु। श्रीकृष्ण उवाच वदस्यो महानाथ पार्वतीरमणेश्वरा दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वरा। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्याद् गुह्यतरं महत् गणेश दुर्गदिव्यं च शृणु वक्ष्यामि भक्तितः त्रिपुरवधवेलायां स्मरणीयं किमीश्वर दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः हैरण्यवस्य दुर्गमिदं वरत्वं भक्तवत्सला। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गे वैनायकं शुभं संग्रामे च संसहने च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात् प्राच्यां रक्षतु हैरम्बः आग्नेयाम् अग्नितेजसा यां यां लम्बोदरो रक्षेत् नैत्यां पार्वतीसुतः प्रतीच्यां वक्रतुण्डश्च वायव्यां वरदा प्रभुः गणेशः पातु औदिच्याम् ईशान्यां ईश्वरस्तथा ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः एवं दशदिशो रक्षेत् हैरम्बो विघ्ननाशनः। हैरम्बस्य दुर्गमिदं त्रिकालं या पठेन्नरः कोटिजन्म कृतं पापम् एकावर्तेन नश्यति। गणेशाङ्गरशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवसमानयेत् मात्रागमसहस्राणि सुरापानि शतानि च तत्क्षणात् तानि नश्यन्ति गणेशतीर्थवन्दनात् नैवेद्यं वक्ततुण्डस्य नरो भुङ्क्ते तु भक्तितः राज्यदानसहस्राणि तेषां फलमवाप्नुयात् कदाचित् पथ्यते भक्त्या हैरण्यवस्य प्रसादतः शाकिनी डाकिनी भूत प्रेतवेतालराक्षसाः ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति च दूरतः भूर्जे वा ताडपत्रे वा दुर्गे रम्यमालिखेत् करमूले धृतं येन करस्थाः सर्वसिद्धयः एकमावर्तनं भक्त्या पठे नित्यं तु यो नरः कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथिवीदानशतानि च गजदानसहस्रं च गणेशस्तवनात्फलम् श्रीगणेशाम्बिकार्पणमस्तु। श्रीकृष्ण उवाच वदस्यो महानाथ
पार्वतीरमणेश्वरा दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वरा। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्याद् गुह्यतरं महत् गणेश दुर्गदिव्यं च शृणु वक्ष्यामि भक्तितः। त्रिपुरवधवेलायां स्मरणीयं किमीश्वर दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः। हैरण्यवस्य दुर्गमिदं वरत्वं भक्तवत्सला। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गे वैनायकं शुभं संग्रामे च संसाने च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्राच्यां रक्षतु हैरम्बः आग्नेयाम् अग्नितेजसा यां यां लम्बोदरो रक्षेत् नैत्यां पार्वतीसुतः। प्रतीच्यां वक्रतुण्डश्च वायव्यां वरदा प्रभुः गणेशः पातु औदिच्याम् ईशान्यां ईश्वरस्तथा ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः। एवं दशदिशो रक्षेत् हैरम्बो विघ्ननाशनः। हैरम्बस्य दुर्गमिदं त्रिकालं या पठेन्नरः कोटिजन्म कृतं पापम् एकावर्तेन नश्यति। गणेशाङ्गरशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवसमानयेत्। मात्रागमसहस्राणि सुरापानि शतानि च तत्क्षणात् तानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्त्रतुण्डस्य नरो भुङ्क्ते तु भक्तितः। राज्यदानि सहस्राणि तेषां फलमवाप्नुयात्। कदाचित् पच्यते भक्त्या हैरण्यवस्य प्रसादतः। शाकिनी डाकिनी भूत प्रेतवेतालराक्षसाः ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति च दूरतः। भूर्जे वा ताडपत्रे वा दुर्गे रम्यमालिखे करमूले धृतं येन करस्थाः सर्वसिद्धयः। एकमावर्तनं भक्त्या पठे नित्यं तु यो नरः। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथिवीदानशतानि च गजदानसहस्रं च गणेशस्तवनात्फलम्। श्रीगणेशाम्बिकार्पणमस्तु। श्रीकृष्ण उवाच वदस्यो महानाथ पार्वतीरमणेश्वरा दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वरा। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्याद् गुह्यतरं महत् गणेश दुर्गदिव्यं च शृणु वक्ष्यामि भक्तितः। त्रिपुरवधवेलायां स्मरणीयं किमीश्वर दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः। हैरण्यवस्य दुर्गमिदं वरत्वं भक्तवत्सला। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गे वैनायकं शुभं संग्रामे च संसाने च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्राच्यां रक्षतु हैरम्बः आग्नेयाम् अग्नितेजसा यां यां लम्बोदरो रक्षेत् नैत्यां पार्वतीसुतः। प्रतीच्यां वक्रतुण्डश्च वायव्यां वरदा प्रभुः गणेशः पातु औदिच्याम् ईशान्यां ईश्वरस्तथा
ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः एवं दशदिशो रक्षेत् हैरम्बो विघ्ननाशनः हैरम्बस्य दुर्गमिदं त्रिकालं या पठेन्नरः कोटिजन्म कृतं पापम् एकावर्तेन नश्यति गणेशाङ्गरशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवसमानयेत् मात्रागमसहस्राणि सुरापानि शतानि च तत्क्षणात् तानि नश्यन्ति गणेशतीर्थवन्दनात् नैवेद्यं वक्ततुण्डस्य नरो भुङ्क्ते तु भक्तितः राज्यदानसहस्राणि तेषां फलमवाप्नुयात् कदाचित् पथ्यते भक्त्या हैरण्यवस्य प्रसादतः शाकिनी डाकिनी भूत प्रेतवेतालराक्षसाः ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति च दूरतः भूर्जे वा ताडपत्रे वा दुर्गे रम्यमालिखेत् करमूले धृतं येन करस्थाः सर्वसिद्धयः एकमावर्तनं भक्त्या पठे नित्यं तु यो नरः कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथिवीदानशतानि च गजदानसहस्रं च गणेशस्तवनात्फलम् श्रीगणेशाम्बिकार्पणमस्तु। श्रीकृष्ण उवाच वदस्यो महानाथ पार्वतीरमणेश्वरा दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वरा। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्याद् गुह्यतरं महत् गणेश दुर्गदिव्यं च शृणु वक्ष्यामि भक्तितः त्रिपुरवधवेलायां स्मरणीयं किमीश्वर दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः हैरम्बस्य दुर्गमिदं वरत्वं भक्तवत्सला। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गे वैनायकं शुभं संग्रामे च संसाने च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात् प्राच्यां रक्षतु हैरम्बः आग्नेयाम् अग्नितेजसा यां यां लम्बोदरो रक्षेत् नैत्यां पार्वतीसुतः प्रतीच्यां वक्रतुण्डश्च वायव्यां वरदा प्रभुः गणेशः पातु औदिच्याम् ईशान्याम् ईश्वरस्तथा ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः एवं दशदिशो रक्षेत् हैरम्बो विघ्ननाशनः हैरम्बस्य दुर्गमिदं त्रिकालं या पठेन्नरः कोटिजन्म कृतं पापम् एकावर्तेन नश्यति गणेशाङ्गरशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवसमानयेत् मात्रागमसहस्राणि सुरापानि शतानि च तत्क्षणात् तानि नश्यन्ति गणेशतीर्थवन्दनात् नैवेद्यं वक्ततुण्डस्य नरो भुङ्क्ते तु भक्तितः राज्यदानसहस्राणि तेषां फलमवाप्नुयात् कदाचित् पथ्यते भक्त्या हैरण्यवस्य प्रसादतः शाकिनी डाकिनी भूत प्रेतवेतालराक्षसाः ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति च दूरतः भूर्जे वा ताडपत्रे वा दुर्गे रम्यमालिखेत् करमूले धृतं येन
करस्थाः सर्वसिद्धयः एकमावर्तनं भक्त्या पठे नित्यं तु यो नरः कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथिवीदानशतानि च गजदानसहस्रं च गणेशस्तवनात्फलम् श्रीगणेशाम्बिकार्पणमस्तु। श्रीकृष्ण उवाच वदस्यो महानाथ पार्वतीरमणेश्वरा दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वर। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्याद् गुह्यतरं महत् गणेश दुर्ग दिव्यं च शृणु वक्ष्यामि भक्तितः त्रिपुरो वधवेलायां स्मरणीयं किमीश्वर। दिव्यदुर्ग प्रसादेन त्रिपुराणां वधः कृतः हैरंवस्य दुर्गमिदं बडत्वं भक्तवत्सला। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गे वैनायकं शुभं संग्रामे च श्मशाने च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्राच्यां रक्षतु हैरम्बः आग्नेयाम् अग्नितेजसा यां यां लम्बोदरो रक्षेत् नैत्यां पार्वतीसुतः। प्रतीच्यां वक्रतुण्डश्च वायव्यां वरदा प्रभुः गणेशः पातु औदिच्याम् ईशान्यां ईश्वरस्तथा ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः। एवं दश दिशो रक्षेत् हैरम्बो विघ्ननाशनः। हैरम्बस्य दुर्गमिदं त्रिकालं या पठेन्नरः कोटिजन्म कृतं पापम् एकावर्तेन नश्यति। गणेशाङ्गरशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवसमानयेत्। मात्रागमसहस्राणि सुरापानि शतानि च तत्क्षणात् तानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्त्रतुण्डस्य नरो भुङ्क्ते तु भक्तितः राज्यदानसहस्राणि तेषां फलमवाप्नुयात्। कदाचित् पथ्यते भक्त्या हैरम्बस्य प्रसादतः शाकिनी डाकिनी भूत प्रेतवेतालराक्षसाः ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति च दूरतः। भूर्जे वा ताडपत्रे वा दुर्गैरम्बमालिखेत् करमूले धृतं येन करस्थाः सर्वसिद्धयः एकमावर्तनं भक्त्या पठे नित्यं तु यो नरः कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथिवीदानशतानि च गजदानसहस्रं च गणेशस्तवनात्फलम् श्रीगणेशाम्बिकार्पणमस्तु। श्रीकृष्ण उवाच वदस्यो महानाथ पार्वतीरमणेश्वरा दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वर। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्याद् गुह्यतरं महत् गणेश दुर्ग दिव्यं च शृणु वक्ष्यामि भक्तितः त्रिपुरो वधवेलायां स्मरणीयं किमीश्वर। दिव्यदुर्ग प्रसादेन त्रिपुराणां वधः कृतः हैरंवस्य दुर्गमिदं बडत्वं भक्तवत्सला। ईश्वर उवाच
शृणु वत्स प्रवक्ष्यामि दुर्गे वैनायकं शुभं संग्रामे च श्मशाने च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात् प्राच्यां रक्षतु हैरम्बः आग्नेयाम् अग्नितेजसा यां यां लम्बोदरो रक्षेत् नैत्यां पार्वती सुतः प्रतीच्यां वक्रतुण्डश्च वायव्यां वरदा प्रभुः गणेशः पातु औदिच्याम् ईशान्यां ईश्वरस्तथा ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः एवं दशदिशो रक्षेत् हैरम्बो विघ्ननाशनः हैरम्बस्य दुर्गमिदं त्रिकालं या पठेन्नरः कोटिजन्म कृतं पापम् एकावर्तेन नश्यति गणेशाङ्गरशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवसमानयेत् मात्रागमसहस्राणि सुरापानि शतानि च तत्क्षणात् तानि नश्यन्ति गणेशतीर्थवन्दनात् नैवेद्यं वक्त्रतुण्डस्य नरो भुङ्क्ते तु भक्तितः राज्यदानसहस्राणि तेषां फलमवाप्नुयात् कदाचित् पठ्यते भक्त्या हैरम्बस्य प्रसादतः शाकिनी डाकिनी भूत प्रेतवेतालराक्षसाः ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति चतुरतः भूर्जे वा ताडपत्रे वा दुर्गैरम्बमालिखेत् करमूले धृतं येन करस्थाः सर्वसिद्धयः एकमावर्तनं भक्त्या पठे नित्यं तु यो नरः कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथिवीदानशतानि च गजदानसहस्रं च गणेशस्तवनात्फलम् श्रीगणेशाम्बिकार्पणमस्तु। श्रीकृष्ण उवाच वदस्यो महानाथ पार्वतीरमणेश्वरा दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वर। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्याद्गुह्यतरं महत् गणेशदुर्गदिव्यं च शृणु वक्ष्यामि भक्तितः त्रिपुरवधवेलायां स्मरणीयं किमीश्वर। दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः हैरम्बस्य दुर्गमिदं वरत्वं भक्तवत्सला। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गे वैनायकं शुभं संग्रामे च श्मशाने च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात् प्राच्यां रक्षतु हैरम्बः आग्नेयाम् अग्नितेजसा यां यां लम्बोदरो रक्षेत् नैत्यां पार्वती सुतः प्रतीच्यां वक्रतुण्डश्च वायव्यां वरदा प्रभुः गणेशः पातु औदिच्याम् ईशान्यां ईश्वरस्तथा ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः एवं दशदिशो रक्षेत् हैरम्बो विघ्ननाशनः हैरम्बस्य दुर्गमिदं त्रिकालं या पठेन्नरः कोटिजन्म कृतं पापम् एकावर्तेन नश्यति। गणेशाङ्गरशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवसमानयेत् मात्रागमसहस्राणि सुरापानि शतानि च तत्क्षणात् तानि नश्यन्ति गणेशतीर्थवन्दनात्
नैवेद्यं वक्त्रतुण्डस्य नरो भुङ्क्ते तु भक्तितः राज्यदानसहस्राणि तेषां फलमवाप्नुयात् कदाचित् पथ्यते भक्त्या हैरण्यवस्य प्रसादतः शाकिनी डाकिनी भूत प्रेतवेतालराक्षसाः ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति च दूरतः भूर्जे वा ताडपत्रे वा दुर्गे रम्यमालिखेत् करमूले धृतं येन करस्थाः सर्वसिद्धयः एकमावर्तनं भक्त्या पठे नित्यं तु यो नरः कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथिवीदानशतानि च गजदानसहस्रं च गणेशस्तवनात्फलम् श्रीगणेशाम्बिकार्पणमस्तु। श्रीकृष्ण उवाच वदस्यो महानाथ पार्वतीरमणेश्वरा दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वरा। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्याद् गुह्यतरं महत् गणेश दुर्गदिव्यं च शृणु वक्ष्यामि भक्तितः त्रिपुरवधवेलायां स्मरणीयं किमीश्वर दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः हैरण्यवस्य दुर्गमिदं वदत्वं भक्तवत्सला। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गे वैनायकं शुभं संग्रामे च संसाने च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात् प्राच्यां रक्षतु हैरम्बः आग्नेयाम् अग्नितेजसा यां यां लम्बोदरो रक्षेत् नैत्यां पार्वतीसुतः प्रतीच्यां वक्रतुण्डश्च वायव्यां वरदा प्रभुः गणेशः पातु औदिच्याम् ईशान्याम् ईश्वरस्तथा ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः एवं दशदिशो रक्षेत् हैरम्बो विघ्ननाशनः। हैरम्बस्य दुर्गमिदं त्रिकालं य पठेन्नरः कोटिजन्म कृतं पापम् एकावर्तेन नश्यति। गणेशाङ्गरशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवसमानयेत् मात्रागमसहस्राणि सुरापानि शतानि च तत्क्षणात् तानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्त्रतुण्डस्य नरो भुङ्क्ते तु भक्तितः राज्यदानसहस्राणि तेषां फलमवाप्नुयात् कदाचित् पथ्यते भक्त्या हैरण्यवस्य प्रसादतः शाकिनी डाकिनी भूत प्रेतवेतालराक्षसाः ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति च दूरतः भूर्जे वा ताडपत्रे वा दुर्गे रम्यमालिखेत् करमूले धृतं येन करस्थाः सर्वसिद्धयः एकमावर्तनं भक्त्या पठे नित्यं तु यो नरः कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथिवीदानशतानि च गजदानसहस्रं च गणेशस्तवनात्फलम् श्रीगणेशाम्बिकार्पणमस्तु। श्रीकृष्ण उवाच वदस्यो महानाथ पार्वतीरमणेश्वरा दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वर। ईश्वर उवाच
शृणु कृष्ण प्रवक्ष्यामि गुह्याद् गुह्यतरं महत् गणेश दुर्ग दिव्यं च शृणु वक्ष्यामि भक्तितः त्रिपुरो वधवेलायां स्मरणीयं किमीश्वर दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः हैरंवस्य दुर्गमिदं वरत्वं भक्तवत्सला ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गे वैनायकं शुभं संग्रामे च संसाने च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात् प्राच्यां रक्षतु हैरम्बः आग्नेयाम् अग्नितेजसा यां यां लम्बोदरो रक्षेत् नैत्यां पार्वतीसुतः प्रतीच्यां वक्रतुण्डश्च वायव्यां वरदा प्रभुः गणेशः पातु औदिच्याम् ईशान्यां ईश्वरस्तथा ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः एवं दशदिशो रक्षेत् हैरम्बो विघ्ननाशनः हैरम्बस्य दुर्गमिदं त्रिकालं या पठेन्नरः कोटिजन्म कृतं पापम् एकार्तेन नश्यति गणेशाङ्गरशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवसमानयेत् मात्रागमसहस्राणि सुरापानि शतानि च तत्क्षणात् तानि नश्यन्ति गणेशतीर्थवन्दनात् नैवेद्यं वक्त्रतुण्डस्य नरो भुङ्क्ते तु भक्तितः राज्यदानसहस्राणि तेषां फलमवाप्नुयात् कदाचित् कथ्यते भक्त्या हैरम्बस्य प्रसादतः शाकिनी डाकिनी भूत प्रेतवेतालराक्षसाः ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति च दूरतः भूर्जे वा ताडपत्रे वा दुर्गे रम्यमालिखेत् करमूले धृतं येन करस्थाः सर्वसिद्धयः एकमावर्तनं भक्त्या पठे नित्यं तु यो नरः कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथ्वीदानशतानि च गजदानसहस्रं च गणेशस्तवनात्फलम् श्रीगणेशाम्बिकार्पणमस्तु। श्रीकृष्ण उवाच वदस्यो महानाथ पार्वतीरमणेश्वरा दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वर ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्याद् गुह्यतरं महत् गणेश दुर्ग दिव्यं च शृणु वक्ष्यामि भक्तितः त्रिपुरो वधवेलायां स्मरणीयं किमीश्वर दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः हैरम्बस्य दुर्गमिदं वरत्वं भक्तवत्सला ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गे वैनायकं शुभं संग्रामे च संसाने च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात् प्राच्यां रक्षतु हैरम्बः आग्नेयाम् अग्नितेजसा यां यां लम्बोदरो रक्षेत् नैत्यां पार्वतीसुतः प्रतीच्यां वक्रतुण्डश्च वायव्यां वरदा प्रभुः गणेशः पातु औदिच्याम् ईशान्यां ईश्वरस्तथा ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः एवं दशदिशो रक्षेत् हैरम्बो विघ्ननाशनः हैरम्बस्य दुर्गमिदं
त्रिकालं या पठेन्नरः कोटिजन्म कृतं पापम् एकावर्तेन नश्यति। गणेशाङ्गरशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवसमानयेत्। मात्रागमसहस्राणि सरापानि शतानि च तत्क्षणात् तानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्ततुण्डस्य नरो भुङ्क्ते तु भक्तितः राज्यदानि सहस्राणि तेषां फलमवाप्नुयात्। कदाचित् पठ्यते भक्त्या हैरण्यवस्य प्रसादतः शाकिनी डाकिनी भूत प्रेतवेतालराक्षसाः ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति च दूरतः। भूर्जे वा ताडपत्रे वा दुर्गे रम्यमालिखेत्। करमूले धृतं येन करस्थाः सर्वसिद्धयः एकमावर्तनं भक्त्या पठे नित्यं तु यो नरः। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथिवीदान शतानि च गजदान सहस्रं च गणेशस्तवनात्फलम्। श्रीगणेशाम्बिकार्पणमस्तु। श्रीकृष्ण उवाच वदस्यो महानाथ पार्वतीरमणेश्वरा दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वरा। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्याद् गुह्यतरं महत्। गणेश दुर्ग दिव्यं च शृणु वक्ष्यामि भक्तितः। त्रिपुरो वधवेलायां स्मरणीयं किमीश्वर दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः। हैरण्यवस्य दुर्गमिदं वरत्वं भक्तवत्सला। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गे वैनायकं शुभं। संग्रामे च संसाने च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्राच्यां रक्षतु हैरम्बः आग्नेयाम् अग्नितेजसा। यां यां लम्बोदरो रक्षेत् नैत्यां पार्वतीसुतः। प्रतीच्यां वक्रतुण्डश्च वायव्यां वरदा प्रभुः। गणेशः पातु औदिच्याम् ईशान्यां ईश्वरस्तथा। ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः। एवं दश दिशो रक्षेत् हैरम्बो विघ्ननाशनः। हैरम्बस्य दुर्गमिदं त्रिकालं या पठेन्नरः कोटिजन्म कृतं पापम् एकावर्तेन नश्यति। गणेशाङ्गरशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवसमानयेत्। मात्रागमसहस्राणि सरापानि शतानि च तत्क्षणात् तानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्ततुण्डस्य नरो भुङ्क्ते तु भक्तितः राज्यदानि सहस्राणि तेषां फलमवाप्नुयात्। कदाचित् पठ्यते भक्त्या हैरण्यवस्य प्रसादतः शाकिनी डाकिनी भूत प्रेतवेतालराक्षसाः ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति च दूरतः। भूर्जे वा ताडपत्रे वा दुर्गे रम्यमालिखेत्। करमूले धृतं येन करस्थाः सर्वसिद्धयः एकमावर्तनं भक्त्या पठे नित्यं तु यो नरः। कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि
पृथिवीदान शतानि च गजदान सहस्रं च गणेशस्तव नात्फलम् श्रीगणेशाम्बिकार्पणमस्तु। श्रीकृष्ण उवाच वदस्यो महानाथ पार्वतीरमणेश्वरा दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वरा। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्याद् गुह्यतरं महत् गणेश दुर्ग दिव्यं च शृणु वक्ष्यामि भक्तितः। त्रिपुरो वधवेलायां स्मरणीयं किमीश्वर दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः। हैरं वस्य दुर्गमिदं वरत्वं भक्तवत्सला। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गे वैनायकं शुभं संग्रामे च श्मशाने च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्राच्यां रक्षतु हैरम्बः आग्नेयाम् अग्नितेजसा यां यां लम्बोदरो रक्षेत् नैत्यां पार्वतीसुतः। प्रतीच्यां वक्रतुण्डश्च वायव्यां वरदा प्रभुः गणेशः पातु औदिच्याम् ईशान्यां ईश्वरस्तथा ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः। एवं दश दिशो रक्षेत् हैरम्बो विघ्ननाशनः। हैरम्बस्य दुर्गमिदं त्रिकालं या पठेन्नरः कोटिजन्म कृतं पापम् एकावर्तेन नश्यति। गणेशाङ्गरशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवसमानयेत्। मात्रागमसहस्राणि सुरापानि शतानि च तत्क्षणात् तानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्त्रतुण्डस्य नरो भुङ्क्ते तु भक्तितः। राज्यदानसहस्राणि तेषां फलमवाप्नुयात्। कदाचित् पथ्यते भक्त्या हैरम्बस्य प्रसादतः। शाकिनी डाकिनी भूत प्रेतवेतालराक्षसाः ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति च दूरतः। भूर्जे वा ताडपत्रे वा दुर्गैरम्बमालिखेत्। करमूले धृतं येन करस्थाः सर्वसिद्धयः। एकमावर्तनं भक्त्या पठे नित्यं तु यो नरः। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथिवीदानशतानि च गजदानसहस्रं च गणेशस्तव नात्फलम् श्रीगणेशाम्बिकार्पणमस्तु। श्रीकृष्ण उवाच वदस्यो महानाथ पार्वतीरमणेश्वरा दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वरा। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्याद् गुह्यतरं महत् गणेश दुर्ग दिव्यं च शृणु वक्ष्यामि भक्तितः। त्रिपुरो वधवेलायां स्मरणीयं किमीश्वर दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः। हैरं वस्य दुर्गमिदं वरत्वं भक्तवत्सला। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गे वैनायकं शुभं संग्रामे च श्मशाने च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्राच्यां रक्षतु हैरम्बः आग्नेयाम् अग्नितेजसा
यां यां लम्बोदरो रक्षेत् नैत्यां पार्वतीसुतः प्रतीच्यां वक्रतुण्डश्च वायव्यां वरदा प्रभुः गणेशः पातु औदिच्याम् ईशान्यां ईश्वरस्तथा ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः एवं दशदिशो रक्षेत् हैरम्बो विघ्ननाशनः हैरम्बस्य दुर्गमिदं त्रिकालं या पठेन्नरः कोटिजन्म कृतं पापम् एकार्तेन नश्यति गणेशाङ्गरशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवसमानयेत् मात्रागमसहस्राणि सुरापानि शतानि च तत्क्षणात् तानि नश्यन्ति गणेशतीर्थवन्दनात् नैवेद्यं वक्त्रतुण्डस्य नरो भुङ्क्ते तु भक्तितः राज्यदानि सहस्राणि तेषां फलमवाप्नुयात् कदाचित् पथ्यते भक्त्या हैरण्यवस्य प्रसादतः शाकिनी डाकिनी भूत प्रेतवेतालराक्षसाः ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति च दूरतः भूर्जे वा ताडपत्रे वा दुर्गे रम्यमालिखेत् करमूले धृतं येन करस्थाः सर्वसिद्धयः एकमावर्तनं भक्त्या पठे नित्यं तु यो नरः कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथिवीदानशतानि च गजदानसहस्रं च गणेशस्तवनात्फलम् श्रीगणेशाम्बिकार्पणमस्तु। श्रीकृष्ण उवाच वदस्यो महानाथ पार्वतीरमणेश्वरा दैत्यसङ्ग्रामवेलायां स्मरणीयं किमीश्वरा। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्याद् गुह्यतरं महत् गणेश दुर्गदिव्यं च शृणु वक्ष्यामि भक्तितः त्रिपुरो वधवेलायां स्मरणीयं किमीश्वर दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः हैरम्बस्य दुर्गमिदं वरत्वं भक्तवत्सला। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गे वैनायकं शुभं संग्रामे च संसाने च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात् प्राच्यां रक्षतु हैरम्बः आग्नेयाम् अग्नितेजसा यां यां लम्बोदरो रक्षेत् नैत्यां पार्वतीसुतः प्रतीच्यां वक्रतुण्डश्च वायव्यां वरदा प्रभुः गणेशः पातु औदिच्याम् ईशान्यां ईश्वरस्तथा ऊर्ध्वं रक्षेत् धूम्रवर्णो यदस्तात् पापनाशनः एवं दशदिशो रक्षेत् हैरम्बो विघ्ननाशनः हैरम्बस्य दुर्गमिदं त्रिकालं या पठेन्नरः कोटिजन्म कृतं पापम् एकार्तेन नश्यति गणेशाङ्गरशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवसमानयेत् मात्रागमसहस्राणि सुरापानि शतानि च तत्क्षणात् तानि नश्यन्ति गणेशतीर्थवन्दनात् नैवेद्यं वक्त्रतुण्डस्य नरो भुङ्क्ते तु भक्तितः राज्यदानि सहस्राणि तेषां फलमवाप्नुयात् कदाचित् पथ्यते भक्त्या हैरण्यवस्य प्रसादतः शाकिनी डाकिनी भूत
प्रेतवेतालराक्षसाः ब्रह्मराक्षसकूष्माण्डाः प्रणश्यन्ति च दूरतः भूर्जे वा ताडपत्रे वा दुर्गे रम्यमालिखे करमूले धृतं येन करस्थाः सर्वसिद्धयः एकमावर्तनं भक्त्या पठे नित्यं तु यो नरः कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदानसहस्राणि पृथिवीदानशतानि च गजदानसहस्रं च गणेशस्तवनात्फलम् श्रीगणेशाम्बिकार्पणमस्तु।